सर्वशः पृथिवीपते सौभद्रश्च महाबाहुः शङ्खान् दद्मु पृथक् पृथक् सघोषो दातराष्ट्राणाम् हृदयानि व्यधारयत् नभश्च पृथिवीं चैव थुमुलो व्यनुनादयन् अत व्यवस्थितान् दृष्ट्वा दातराष्ट्रान् खपित्वचः प्रवृत्ते शस्त्रसम्पाते धनुरुद्यम्य पाण्डवः हृषीकेशं तदा वाक्यम् इदमाह महीपते अर्जुन उवाच सेनयोरुभयोर्मध्ये रथं स्थापय मे च्युत यावदेता निरीक्षेऽहं यो दुःखमानवस्थितान् कैर्मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे योत्स्यमानानवेक्षेऽहं ययेत्रेऽत्र समागतः दातराष्ट्रस्य दुर्बुद्धे युद्धे प्रियचि केशवः सञ्जय उवाच एवमुक्तो कृषीकेशो उडाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमम् भीष्मद्रोणप्रमुखतः सर्वेषां च महीक्षिताम् उवाच पात्र पश्यैतान् समवेतान् कुरुनिति तत्रापश्य स्थितान् पात्रः पितॄणत पितामहान् आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सहिंसता श्वशुरान् सुकृदश्चैव सेनयोरुभयोरपि तान् सखीं ससकौन्तेयः सर्वान् बन्धूनवस्थितान् कृपया परया विष्टो विशीदन्दिनमब्रवीत् अर्जुन उवाच दृष्ट्वेमं स्वजनं कृष्ण युयुत्सुं समुपस्थितम् सीदन्ति मम गात्राणि मुखं च परिशुष्यते वेपतुश्च शरीरे मे रोमहर्षश्च जायते खाण्डीवं संस्त्रते हस्ता त्वच्चैव परिदह्यते न च शक्नोम्यवस्थातुं भ्रमतीव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयोनुपश्यामि हत्वा स्वजनमाहवे न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च किं नो राजेन गोविन्द किं भोगैः